दुष्ट श्रें श्रों ह्रीं हरिं भजे अर्चनादस्त विश्वाण्डं श्रें श्रों ह्रीं हरिं भजे विश्वंभरं विरोवाक्षं श्रें श्रों ह्रीं हरिं भजे रङ्गनाथं दयानाथं दीनबन्धुं जगद्गुरुं गणकोलाहलं धीरं श्रें श्रों ह्रीं हरिं भजे मन्द्रराजासनारूढं मार्ताण्डोज्ज्वलतेजसं मणिरत्नकिरीटाढ्यं श्रें श्रों ह्रीं हरिं भजे आहाहूह्वादि गन्धर्वैः स्तूयमानमदाम्बुज उग्ररूपधरं देवं श्रें श्रों ह्रीं हरिं भजे विधिवेदप्रदं वीरं विघ्ननाशं रमापतिं वज्रखड्गधरं धीरं श्रें श्रों ह्रीं हरिं भजे विष्णुशब्दस्तम्भं दुष्टराक्षसनाशनं दुर्निरीक्षं दुराधर्षं श्रें श्रों ह्रीं हरिं भजे जलत्पावकसङ्काशं ज्वालामालामुखाम्बुजं दार्ढ्यनाशनं श्रीयुतं श्रें श्रों ह्रीं हरिं भजे लम्बेजदेवनाथं दीर्घवक्त्रं महाभुजं लक्ष्यालिङ्गितवक्षस्कं श्रें श्रों ह्रीं हरिं भजे मन्त्रे भूतकरस्कृष्णं धर्मवैकुण्ठनायकं मन्त्रजापकसान्निध्यं श्रें श्रों ह्रीं हरिं भजे सर्वाण्डकोशमाराध्यं सर्वाण्डान्तरवासिनम् अष्टादशकण्ठभैरुण्डं श्रें श्रों ह्रीं हरिं भजे कोमलांशवज्राणां समदष्टैर्मुखे स्थितं षड्वक्षगरं व्याघ्रं श्रें श्रों ह्रीं हरिं भजे विमानसञ्चारं भुक्तिभक्तिवरप्रदम् अयास्यं ज्ञानदातारं श्रें श्रों ह्रीं हरिं भजे कंशप्तगगनो वेदम् अमलाविदोदनं सर्वे समयप्रदं लोढं श्रें श्रों ह्रीं हरिं भजे मृगोरक्षणं परं भूतं भूतोत्साडनकरम् आञ्जनेयमुखं वीरं श्रें श्रों ह्रीं हरिं भजे इदवर्णं दीर्घनासं नागाभरणभूषितं गरुडास्यं महाधीरं श्रें श्रों ह्रीं हरिं भजे हं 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 शब्दसहितं मानवाराधनोत्सुकं मल्लोकवस्त्रं भेदग्धं श्रें श्रों ह्रीं हरिं भजे भीमाक्षनासिको वेदं वेदग्धहरतत्परं हरणेन्द्रमुत्सङ्गं श्रें श्रों ह्रीं हरिं भजे षड्वक्त्रपूजिताङ्गराक्षं दुष्टगोरपुरमण्डलं वमनाङ्गं महादत्तं श्रें श्रों ह्रीं हरिं भजे अङ्गारकिङ्किरीकारं ज्ञानमूर्तिं भरावतिं वराहाङ्गं उदाराङ्गं श्रें श्रों ह्रीं हरिं भजे सर्वभयज्ञं सर्वभूतानां प्रह्लादाभीष्टदायिनो सिंहस्तम्भसम्भोज्यं श्रें श्रों ह्रीं हरिं भजे चापरं विप्रं परिमाणशमनिं भजे वामनं नृपमास्थाय श्रें श्रों ह्रीं हरिं भजे योगं क्षत्रियाणां मुग्धस्निग्धमुखाम्बुजं चावलज्ञं वरं देवं श्रें श्रों ह्रीं हरिं भजे शक्तयुक्तबोधं दुष्करावनमर्दनं रामं यवनवक्त्राक्षं श्रें श्रों ह्रीं हरिं भजे द्युं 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 वेणुनादं ब्रह्मरुद्रादिसेवितं यशोदातनयं कृष्णं श्रें श्रों ह्रीं हरिं भजे द्युं द्युं वेणुनादं ब्रह्मरुद्रादिसेवितं यशोदातनयं कृष्णं श्रें श्रों ह्रीं हरिं भजे हरिणाक्षं मग्निरोहं गच्छनाशनतत्परं ज्वालामालपूरिताङ्गं श्रें श्रों ह्रीं हरिं भजे महानायकं महादात्मं महाभीष्टप्रदायको दक्षिणवनं शान्तं श्रें श्रों ह्रीं हरिं भजे संयुक्तं शार्ङ्गधन्वानमीश्वरं सर्वास्त्राभरणो वेदं श्रें श्रों ह्रीं हरिं भजे स्मरणमात्रेण भूतवेदालराक्षसाः प्रणगम्यान्ते श्रें श्रों ह्रीं हरिं भजे अम्बीधरातं सर्वेषु वरदं वरयाम्यहं वायुभूतं लक्ष्मीशं श्रें श्रों ह्रीं हरिं भजे ॐ श्रों नमः भारद्वाजकुटुं स्तोत्रं मन्त्रजावर्णसम्भवो जगत्पठनमात्रेण सर्वदुःखविनाशनो राजवश्यं जगद्वश्यं सर्ववश्यं भवेत् ध्रुवं भूतप्रेतपिशाचादि यादुर्भक्षरस्कराः पुरादेवा प्रणश्यन्ते सत्यं सत्यं न संशयः विद्यार्थे लभते विद्यात् धनार्थे लभते धनो सर्वार्थे
सर्वमाप्नोति मोक्षार्थी मोक्षमाप्नुयात् यं यं कामगते चित्तं तं तं प्राप्नोति निश्चयो ॐ श्रो